हरिः ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवेन भुवमश्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पतान शृण्वन्नोतिभिः सेदसाधनम् प्रणो देवी सरस्वती वाचेभिर्वाजिनीवते धीनामवित्रयवतो गणेशाय नमः सरस्वत्यै नमः श्रीगुरुभ्यो नमः हरिः ॐ भ्रातरग्निं भ्रातरिन्द्रगं हवामहे भ्रातर्मित्रा वरुणः भ्रातरश्विनः भ्रातर्जितं भूषणं ब्रह्मणस्पतिं भ्रातः सोमवतरुद्रगं हुवेम भ्रातर्जितभगमुग्रगं हुवेम अयं पुत्रमदिथेर्षो विदर्थात् आर्द्रश्चिध्यं मन्यमानस्तुरश्चित् राजाचिध्यं भगं भक्षेभ्यः भगप्रणेधर्भगः सत्यराजः भगे बान्धियमुतपदन्नः भगप्रणोचनयगो विरश्वैः भगप्ररभर्हवन्तः स्यामः उदेधानीं भगवन्तः स्यामः उत प्रविद्वोतमध्येहन्नः उदादिदा भगवन् सूर्यश्च वयं देवानागं सुमतौ श्यामः भग एव भगवागुमस्तु देवाः तेन भयं भगवन्तः स्यामः त्वं त्वावगः सर्वहिज्यो हवीमि क्षणो भगपुर एताववेह समद्भरा योषसो नमन्था दधिघ्रावे भुषये वदाय अर्वाचीर्णं वसुविधं वहन्नः रसमिवाश्वाभाजिनः वहन्तो अश्वावतेर्भौमतेर्न उषासः वीरमतेर्सदमुच्चन्तु भद्राः धृतं दुहानागुं दुष्पथप्रवीणाः योऽहं पादस्वस्तुभिः सदा नः यो माग्नेर्भागिरहं सन्तमता भागं शिखेर्षते अभागमग्नेतं कुरु मामग्नेर्भागिनं कुरु यो मां पुष्पं वेद पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमावां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति एवं भेद योपामायतनं वेद आयतनवान् भवति अग्निर्वा अपामायतनम् आयतनवान् भवति योऽग्निरायतनं वेद आयतनवान् भवति आपो वाग्निरायतनम् आयतनवान् भवति एवं भेद योपामायतनं वेद आयतनवान् भवति वायुर्वापामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति एवं भेद योपामायतनं वेद आयतनवान् भवति असौ वै तपन्नपामायतनम् आयतनवान् भवति यो मुष्यतपथः आयतनं वेद आयतनवान् भवति आपो वा मुष्यतपथायतनम् आयतनवान् भवति एवं भेद योपामायतनं वेद आयतनवान् भवति चन्द्रमा वापामायतनम् आयतनवान् भवति यश्चन्द्रमसः आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमसः आयतनम् आयतनवान् भवति एवं वेद अपामायतनं वेद आयतनवान् भवति नक्षत्राणि वा अपामायतनम्
आयतनवान् भवति यो नक्षत्राणामायतनं वेद आयतनवान् भवति आपो वै नक्षत्राणामायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति पर्जन्यो वापामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति एवं वेद योपामायतनं वेद आयतनवान् भवति संवत्सरो वापामायतनम् आयतनवान् भवति यत्संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं वेद योऽप्सुनाभं प्रतिष्ठितां वेद राजाधिराजाय प्रतीयसाहिने वयं वैः श्रवणाय कुर्महे ममे कामान् कामकामाय वह्यम् कामेश्वरो वैः श्रवणो दधातु कुबेराय वै श्रवणाय महाराजाय नमः प्रजयाधरे रक्षाघे दैके अमृतत्वमानसो हरेण नाथं निहितं गुहायां बिभ्राजते तच्छतयोभिशन्ति वेदान्तविज्ञानसुरक्षितार्थान्यासयोगात् जतयः शुद्धसत्ताः ते ब्रह्मलोके तुपरान्तकाले परामृतात् परिमुच्यन्ते सर्वे दक्षं विभावं परमेश्वभूतं यत्पुण्डरीकम् उरमध्यसद्भ्यस्तम् तत्रापि सखरं गगनं विशोधस्तस्मिन् यदन्तम् तदुपासितव्यम् यो वेदादौ स्वरप्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतिलीनस्य यः परस्य महेश्वरः ॐ सहना भवतु सहनो भुनक्तु सह वीर्यं करभावहै तेजस्विनावधीतमस्तु मा विद्विषावहैः ॐ शान्ति शान्ति शान्तिः श्रीगुरुभ्यो नमः हरिः ओम् गजमुख गणपति देवा गणेश गजमुख गणपति देवा गणेश गजमुख गणपति देवा गणेश गजमुख गणपति देवा गणेश शरणं शरणं देवा गणेश शरणं देवा गणेश
बाबा शिरडी के साईं हरे कृष्ण बाबा शिरडी के साईं हरे कृष्ण बाबा शिरडी के साईं हरे कृष्ण बाबा तुम हो हमारे प्यारे साईं बाबा तुम हमारे प्यारे साईं बाबा शिरडी के साईं
समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु समस्तलोका सुखिनो भवन्तु शांति शांति शांति। जय बोलो भगवान श्री सत्य साई बाबा जी की।